सिद्धान्तबिन्दुः अष्टमस्य श्लोकस्य व्याख्याने व्याप्यारोपेण व्यापकप्रसञ्जनात्मकस्य तर्कस्य इच्छाधीनतया भ्रमप्रमाविलक्षणत्वादिति एतावत्पर्यन्तम् अस्माभिर्विचारितम्। अग्रे अत एव मनननिदिध्यासनसहिते श्रवणाख्ये वेदान्तवाक्यविचारे श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इत्यादि विधिरप्युपपद्यते। अतः एव इत्युक्ते तर्कः इत्ययं प्रमा वा अप्रमा वा न भवति। तर्कः ज्ञानत्वेन सिद्धान्ते न स्वीक्रियते, किन्तु ज्ञानभिन्नः ज्ञानभिन्नं किंचित् मानसं कर्म इत्युच्यते। ज्ञानभिन्नः इच्छाधीनः कश्चन मानसव्यापारः तर्कः इति पूर्वमेव सिद्धम्। इदानीं वेदान्ते क्वचित् ईदृशी शंका वर्तते। सा का इति चेत् श्रवणं मननं निदिध्यासनम् एतत्त्रयम् अपि ज्ञानम् इति कैश्चित् स्वीक्रियते। तत्र केषाञ्चित् एवं मतं वर्तते। श्रुतिकरणकशाब्दबोधः श्रवणम् इति। श्रुतिकरणकशाब्दबोधः यदा वयं वेदान्तवाक्यं शृण्मः तदा अस्माकं मनसि यः शाब्दबोधः उदेति सः श्रवणम् इति। इत्युक्ते श्रवणं नाम किञ्चित् ज्ञानम् इति एतेषां मतम्। अपि च मननं नाम किम् इति चेत् मननम् अनुमितिः। वेदान्तवाक्यश्रवणानन्तरं तत्संभावनार्थम् अनुमानं प्रयुज्यते। तस्मात् अनुमानात् यज्ञानम् उदेति। अनुमानादुत्पन्नं यज्ञानं वर्तते निश्चयात्मकं ज्ञानं। तादृशं ज्ञानम् अनुमितिशब्देन अभिप्रेयते। तादृशं ज्ञानम् एव मननम् इत्येतेषां मतम्। निदिध्यासनं किम् इति चेत् धारावाहिकात्मगोचरवृत्तिः। आत्मगोचरा धारावाहिका वृत्तिः नैरन्तर्येण उत्पद्यमाना आत्मगोचरा वृत्तिः अहं ब्रह्मास्मीति वृत्तिः एव निदिध्यासनम्
इत्युक्ते निदिध्यासनस्यापि ज्ञानत्वम् एव भवति। एवं श्रवणादीनां ज्ञानत्वं कैश्चिदभ्युपगम्यते। यदि श्रवणादीनि ज्ञानरूपाणि इत्यभ्युपगम्यते चेत् तत्र कश्चित् क्लेशो वर्तते। सः क्लेशः कः इति चेत् बृहदारण्यके किञ्चित् वाक्यं वर्तते, आत्मा वा अरे द्रष्टव्यः, श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इति। अस्मिन् वाक्ये द्रष्टव्यः इत्यत्र सिद्धान्तिना विधिः नाङ्गीक्रियते। द्रष्टव्यः इति तव्यः तव्यप्रत्ययः श्रूयते। प्रायः तव्यप्रत्ययः विध्यर्थको भवति, किन्तु द्रष्टव्यः इत्यत्र तव्यप्रत्ययः विध्यर्थको भवितुं नार्हति इति भाष्यकाराः स्वयमेवोद्घोषयन्ति। तद्विषये लिङ्गादयः श्रूयमाणा अपि अनियोज्यविषयत्वात् कुण्ठीभवन्ति उपलादिषु प्रयुक्तक्षुरतैक्ष्ण्यादिवत् इति ब्रह्मसूत्रस्य चतुर्थस्य सूत्रस्य भाष्यं वर्तते। द्रष्टव्यः इत्यत्र विधिः न अभिप्रेतः। कुतः इति चेत् ज्ञाने विधिर्न भवितुमर्हति। कुतः? ज्ञानं वस्तुतन्त्रम्। वस्तुतन्त्रे ज्ञाने विधिः न भवितुमर्हति। तदेवाचार्यैरुच्यते वस्तुप्राधान्ये सति अपुरुषतन्त्रत्वादिति। तस्मात् द्रष्टव्यः इत्यत्र विधिः नास्ति इत्येतत् अस्माकं सम्मतमेव। किन्तु ततः परं श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इत्यस्ति। अत्रापि विधिरस्ति वा न वा इति चेत् सिद्धान्तिना अत्र विधिरभ्युपगम्यते। श्रोतव्यः मन्तव्यः निदिध्यासितव्यः इत्येतेषु स्थानेषु यः तव्यप्रत्ययः श्रूयते सः विधित्वेनैव अङ्गीक्रियते। वस्तुतः विवरणाचार्यैः तत्र नियमविधिः इत्युच्यते। श्रोतव्यः इत्यादिषु नियमविधिः विवरणकारैरङ्गीकृतो वर्तते। इदानीं अत्र एवं शंका भवति, यदि श्रोतव्यः इत्यादिषु विधिरङ्गीक्रियते तर्हि कथं विधिः भवितुमर्हति इति। कुतः? श्रोतव्यः इति श्रवणमुच्यते। तत्र धात्वर्थः श्रवणं। श्रोतव्यः इत्यत्र श्रवणं तु ज्ञानम् इति कैश्चिदभ्युपगम्यते खलु। यदि श्रवणं नाम किञ्चित् ज्ञानं भवति
तर्हि तत्र विधिः कथं संगच्छते इति प्रश्नः आयाति। तस्य उत्तरमिदम् अस्माभिः श्रवणादिकं ज्ञानत्वेन न स्वीक्रियते। श्रवणं वा मननं वा निदिध्यासनं वा ज्ञानम् इति अस्माभिर्न स्वीक्रियते। किं तर्हि श्रवणादिकं तर्करूपम् इत्यस्माभिरभ्युपगम्यते। श्रवणं नाम कश्चन तर्कविशेषः। यथा पूर्वस्मिन् अवसरे अस्माभिः तर्कः नाम कः इति दृष्टं, तादृशः तर्कविशेषः एव श्रवणादिकं नाम। तर्कस्य इच्छाधीनत्वात् तद्विषये विधिः भवितुमर्हति। तद्विषये यदि विधिः स्वीक्रियते तर्हि कोऽपि दोषो नास्ति। तस्मादेव श्रवणादिविधयः अपि उपपद्यन्ते इत्याचार्याः ब्रुवन्ति। अतएव मनननिदिध्यासनसहिते श्रवणाख्ये वेदान्तवाक्यविचारे, श्रवणं नाम वेदान्तवाक्यविचारः, अयं विचारः तर्कात्मको भवति। तदग्रे स्पष्टीभविष्यति। मनननिदिध्यासनसहिते श्रवणः इति कश्चन वेदान्तवाक्यविचारः। इदं श्रवणं मनननिदिध्यासनसहितं भवति। इत्युक्ते श्रवणं मननं निदिध्यासनम् इति त्रिषु साधनेषु श्रवणम् अंगितया स्वीक्रियते। एतेषु त्रिषु श्रवणस्य प्राधान्यं वर्तते। अन्ययोः तस्य अंगत्वम् अस्माभिरुच्यते। मनननिदिध्यासने श्रवणस्य अंगभूते भवतः इति सिद्धान्तः। तस्मादेव मनननिदिध्यासनसहिते श्रवणाख्ये इत्युक्तम्। मनननिदिध्यासनसहकृते श्रवणाख्ये इत्यभिप्रायः। मनननिदिध्यासनयोः अंगत्वसूचनार्थं मनननिदिध्यासनसहिते इत्युक्तम्। सहितम् इत्युक्ते तत्सहकारी भवति इत्यभिप्रायः। यथा पुत्रेण सह पिता गच्छति इति वदामः। पित्रा सह पुत्रः गच्छति इति प्रायः नोच्यते। वक्तुं शक्यते, दोषः नास्ति, किन्तु प्रायः नोच्यते। कुतः? तत्र सूत्रमेव वर्तते, सहयुक्ते अप्रधाने इति। सह शब्देन योगे अप्रधाने तृतीया भवति। तस्मात् पुत्रेण सह पिता गच्छति इति यदा वदामः तदा तत्र पुत्रस्य अप्राधान्यमस्ति। गमनाख्ये कर्मणि पुत्रस्य अप्राधान्यं वर्तते। पिता प्रधानो भवति। एवं चेत् अत्रापि मनननिदिध्यासनसहिते इत्युक्ते सति मनननिदिध्यासनयोः अप्राधान्यं गम्यते श्रवणापेक्षया।
तस्मात् मनननिदिध्यासनयोः अंगत्वं श्रवणांगत्वम् अस्मिन् सूचितं भवति। मनननिदिध्यासनसहिते श्रवणाख्ये वेदान्तवाक्यविचारे श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इत्यादि विधिः अपि उपपद्यते। विधिः उपपद्यते। कुतः उपपद्यते इति चेत् अस्माभिः श्रवणादीनां ज्ञानत्वं न स्वीक्रियते, किन्तु तर्करूपत्वम् अङ्गीक्रियते। इच्छाधीनं तर्करूपत्वम् अङ्गीक्रियते। तस्मात् श्रवणादिषु विधिः उपपद्यते। इच्छाधीनव्यापारत्वात् श्रवणादीनां तेषु विधिरुपपद्यते। इदानीं श्रवणादीनां स्वरूपं किमित्युच्यते? तस्य चतुर्विधान्वयव्यतिरेकादितर्करूपत्वात्। तस्य इत्युक्ते श्रवणस्य चतुर्विध अन्वयव्यतिरेकादितर्करूपत्वात्। श्रवणस्य तर्करूपत्वात्। श्रवणं तर्करूपं भवति। कीदृशः तर्कः इति चेत् चतुर्विधान्वयव्यतिरेकादि। तत्र चतुर्विधः अन्वयव्यतिरेकः उच्यते। तादृशः तर्कः श्रवणं भवति इति। केते अन्वयव्यतिरेकाः इत्युच्यते? दृग्दृश्यान्वयव्यतिरेकः, साक्षिसाक्ष्यान्वयव्यतिरेकः, आगमापायि तदवध्यन्वयव्यतिरेकः, दुःखिपरमप्रेमास्पदान्वयव्यतिरेक इति। एवं चतुर्विधः अन्वयव्यतिरेकः। प्रथमः दृग्दृश्यान्वयव्यतिरेकः। अत्र अन्वयव्यतिरेकः इत्युक्ते अन्वयः च व्यतिरेकः च इति न वक्तव्यम्। प्रायः अन्यत्र अन्वयश्च व्यतिरेकश्च अन्वयव्यतिरेकौ इति अवगम्यते, किन्तु अत्र तथा नास्ति। अत्र तृतीयासमासः करणीयः। अन्वयेन व्यतिरेकः अन्वयव्यतिरेकः इति। अन्वयेन व्यतिरेकः अन्वयव्यतिरेकः। यथा अत्र अन्वयः इत्युक्ते तादात्म्यम् इत्यभिप्रायः। दृग्दृश्ययोः अन्वयः वर्तते इत्युक्ते तादात्म्यं वर्तते। दृग्दृश्ययोः तादात्म्यं विचार्य तद्वारा तयोः व्यतिरेकः निश्चीयते। तत्कथमिति चेत् दृश्यं दृशा सह एव वर्तते। दृग् विना दृशं विना दृश्यं न दृश्यते। इत्युक्ते दृशा दृश्येण सह सदा अन्वयः अस्ति।
सदा सम्बन्धः अस्ति। किन्तु तत्र दृश्यं व्यभिचरति। यद्व्यभिचारिस्वरूपं तादृशं दृश्यं सत्यं न भवितुमर्हति। किन्तु सर्वदृश्यान्वयी दृक्पदार्थः कमपि दृश्यं न व्यभिचरति इति अन्वयद्वारा दृक्पदार्थस्य दृश्येण सह सदा अन्वयद्वारा व्यभिचारिणः दृश्येण सह दृशः सदा अन्वयद्वारा तस्य तद्व्यतिरिक्तत्वं निश्चीयते इति अन्वयव्यतिरेकः। अयमपि तर्करूपः इत्येव आचार्यैरुच्यते। यथा व्याख्यानं पठामि। दृशि दृश्यानाम् अन्वयेन व्यतिरेकः इत्यर्थः। दृग्दृश्यान्वयव्यतिरेकः इत्युक्ते दृशि दृश्यानाम् अन्वयेन व्यतिरेकः। अन्वयः तादात्म्यादिः। अत्र अन्वयः इत्युक्ते तादात्म्यादिः कश्चन सम्बन्धः। तस्य कल्पितत्वात् दृग्दृश्ययोः सम्बन्धस्य कल्पितत्वात् तत्प्रतियोगिनाम् अनात्मनाम् अन्वयेनैव व्यतिरेकः सिद्ध्यति इति भावः। तत्प्रतियोगिनाम् अनात्मनाम् यस्य सम्बन्धो वर्तते तादृशस्य दृश्यरूपस्य अनात्मनः अन्वयेन व्यतिरेकः सिद्ध्यति। तथा च स्वप्रकाशदृशः तादात्म्येन आभातं जडम्। इदानीं तर्करूपत्वं प्रदर्श्यते। कथम् अन्वयव्यतिरेकः इति तर्करूपो भवति इत्येतत् व्याख्यानकारैः प्रदर्श्यते। स्वप्रकाशदृशः तादात्म्येनाभातं जडम्। जडरूपं दृश्यं स्वप्रकाशचितः तादात्म्येन आभाति, तादात्म्येन प्रकाशते। तादृशं जडं यदि सत्यं स्यात्, यदि सत्यं भवति तदा जडत्वादिना स्वप्रकाशात् अत्यन्तविलक्षणं न स्यात्। तदा जडत्वादिना स्वप्रकाशात् अत्यन्तविलक्षणं न स्यात् इति तर्को बोध्यः। ईदृशः तर्कः अस्ति। इत्युक्ते दृशि तादात्म्येन प्रतीयमाने दृश्ये आदौ व्याप्यारोपः क्रियते। तर्कः नाम कः? व्याप्यारोपेण व्यापकारोपस्तर्कः इत्यस्माभिः पूर्वं दृष्टम्। दृशा दृक्पदार्थेन चैतन्येन सह तादात्म्येन प्रतीयमाने दृश्ये आदौ व्याप्यारोपः क्रियते। तत्कथं? सत्यत्वस्य आरोपः। अत्र एवम् अवगन्तव्यं, यत्र यत्र सत्यत्वं तत्र तत्र चैतन्यत्वम् इति व्याप्तिः। यत्र यत्र सत्यत्वं तत्र तत्र स्वप्रकाशत्वम् इति वा चैतन्यत्वं वा इति व्याप्तिः स्वीकरणीया। अत्र सत्यत्वम् आरोप्यते तस्मिन्। यदि सत्यं स्यात् इति व्याप्यारोपः, तदा जडत्वादिना
स्वप्रकाशात् अत्यन्तविलक्षणं न स्यात्। यदि सत्यं भवति तर्हि जडरूपत्वं न स्यात्। इत्युक्ते स्वप्रकाशत्वं स्यात्, दृश्यस्यापि स्वप्रकाशत्वं स्यात् इति व्यापकारोपः। यदि दृश्यं सत्यं तर्हि दृश्यं स्वप्रकाशं स्यात् इति व्याप्यारोपेण व्यापकारोपः। किन्तु स्वप्रकाशत्वं तु न दृश्यते अस्माकं। दृश्याः स्वप्रकाशाः न भवन्ति इत्येतदस्माकम् अनुभवसिद्धम्। तस्मादेव दृश्यानां मिथ्यात्वं निश्चीयते। तस्मात् दृश्यं सत्यं न भवितुमर्हति इति। ईदृशः तर्कः दृग्दृश्यान्वयव्यतिरेकः इत्युक्तः। अपरः साक्षिसाक्ष्यान्वयव्यतिरेकः इति। तृतीयः आगमापायि तदवधि अन्वयव्यतिरेकः। आगमापायि तदवध्यन्वयव्यतिरेकः इति तृतीयः। इत्युक्ते दृश्यम् अनात्मा आगमापायि भवति। आत्मा तु आगमापायिनां दृश्यानाम् अनात्मनाम् अवधिः भवति। तेषां साक्षित्वेन तेषाम् अवधिः भवति। अवधिः इत्युक्ते तस्य आगमापायित्वं नास्ति। यदपेक्षया अन्यत् सर्वम् आगमापायि भवति तदेव आगमापायिनः अवधिः इत्युच्यते। आगमापायि तदवध्यन्वयव्यतिरेकः। दुःखि परमप्रेमास्पदान्वयव्यतिरेकः। चतुर्थः अन्वयव्यतिरेकः दुःखि परमप्रेमास्पद अन्वयव्यतिरेकः इति। अनात्मा दुःखी भवति। अनात्मरूपम् अन्तःकरणादिकं दुःखी भवति। एतत् सर्वं व्याख्याने विस्तरेण उक्तं वर्तते। यथा द्वितीयान्वयव्यतिरेकविषये साक्षिणि साक्ष्यस्य अन्वयेन व्यतिरेकः इत्यर्थः। साक्षिणि साक्ष्यस्य अन्वयेन इत्युक्ते सम्बन्धेन तादात्म्येन, व्यतिरेकः इत्युक्ते तादात्म्यं विचार्य व्यतिरेकस्य निश्चयः। व्यतिरेकश्च प्राग्वद्बोध्यः। प्राग्वदित्युक्ते यथा दृग्दृश्ययोरन्वयव्यतिरेकः कृतः तथैव साक्षिसाक्ष्ययोरपि अन्वयव्यतिरेकः। तर्कश्च अत्र तर्कप्रयोगः कथं भवति इति चेत् अधिष्ठानभूतनिर्विकारसाक्षितादात्म्येन भातं जडम्। अधिष्ठानभूतनिर्विकारसाक्षितादात्म्येन भातं यज्जडं, यत् साक्ष्यम् इत्युक्ते दृश्यम् इत्यभिप्रायः, तत् जडं भवति। यदि सत्यं स्यात्, यदि तादृशं साक्ष्यं सत्यं भवेत्, सविकारं न स्यात् इति तर्कः। अत्र इयं व्याप्तिः आश्रिता भवति। यत्र यत्र सत्यत्वं तत्र तत्र निर्विकारत्वम् इति। यत्र यत्र सत्यत्वं तत्र तत्र निर्विकारत्वम्। तस्मादत्र यदि सत्यं स्यात् तर्हि सविकारत्वं न स्यात्।
किन्तु अनात्मनां सविकारत्वं दृश्यते, साक्ष्याणां सविकारत्वं दृश्यते इति कृत्वा तेषां सत्यत्वं न भवितुमर्हति इति तर्कः। तृतीयः, आगमापायिनः तदवधौ उत्पत्तिविनाशधर्मकस्य बाधकधीविषये अन्वयेन व्यतिरेकः इत्यर्थः। आगमापायिनः, दृश्यं सर्वम् आगमापायि भवति, कदाचित् दृश्यते कदाचित् न दृश्यते। तदवधौ तस्य अवधिः साक्षी एव भवति। कुतः? साक्षी कदापि न अपायं याति, न गच्छति, न अदृश्यं भवति, अदृश्यो भवति, सर्वदा तिष्ठति। उत्पत्तिविनाशधर्मकस्य, आगमापायी इत्युक्ते उत्पत्तिविनाशधर्मकः इत्यर्थः। बाधकधीविषये, अयम् आगमापायी बाधकधियः विषयो भवति। यत् कदाचिदस्ति कदाचिन्नास्ति तद् बाधितुं शक्यते। तस्मात् किन्तु आत्मा आगमापायी न भवति, तस्मात् तस्य बाधः न शक्यते। तर्कश्च, अत्र तर्कः प्रदर्श्यते। नित्यधर्मि तादात्म्येन भातं जडम्। नित्यधर्मी इत्युक्ते आत्मा। आत्मा नित्यो भवति। नित्येन सह तादात्म्येन भातं यद् जडं वर्तते, यदि सत्यं स्यात् तदा उत्पत्तिविनाशि न स्यात् इति तर्कः। अत्र यत्र सत्यत्वं तत्र उत्पत्तिविनाशशालित्वं नास्ति। यत्र सत्यत्वं तत्र उत्पत्तिविनाशशालित्वाभावः इति व्याप्तिः तां व्याप्तिमाश्रित्योच्यते। यदि सत्यं भवेत् तर्हि उत्पत्तिविनाशशालित्वं न स्यादिति। चतुर्थः, दुःखिनः परमप्रेमास्पदे अन्वयेन व्यतिरेकः इत्यर्थः। तर्कश्च, प्रेमास्पदानन्दतादात्म्येन भातं जडम्। प्रेमास्पदानन्दतादात्म्येन जडं भाति। आत्मतादात्म्येन आनन्दरूपस्य आत्मनः तादात्म्येन जडं भाति। यदि सत्यं स्यात्, यदि तादृशं जडं सत्यं स्यात्, तदा दुःखो दुःखसाधनं च न स्यात्। तर्हि जडं दुःखः वा दुःखरूपं वा दुःखसाधनरूपं वा न स्यात् इति तर्कप्रयोगः। एवं चतुर्विध अन्वयव्यतिरेकः श्रवणादीनां रूपं भवति। इदानीम् एतत् चतुर्विधापेक्षया अन्यः पंचमोऽपि कश्चन तर्कः प्रदर्श्यते। अनुवृत्तिव्यावृत्तान्वयव्यतिरेकः पंचमः इति। अनुवृत्तव्यावृत्त अन्वयव्यतिरेकः अयं पंचमः अन्वयव्यतिरेकः। पूर्वोक्त चतुष्प्रकारापेक्षया अन्योपि कश्चन अन्वयव्यतिरेकः वक्तुं शक्यते, कैश्चिदुच्यते अपि। अनुवृत्ते व्यावृत्तस्य अन्वयेन व्यतिरेकः इत्यर्थः। अनुवृत्ते यः अनुवर्तते, कः अनुवर्तते इति चेत् आत्मा अनुवर्तते। तिसृषु अपि अवस्थासु आत्मा अनुवर्तते। व्यावृत्तस्य व्यावृत्तं किम्? अनात्मा व्यावृत्तं भवति। अनात्मा व्यावर्तते।
यः अनात्मा जाग्रदवस्थायां दृश्यते सः स्वप्नावस्थायां नास्ति, यः स्वप्नावस्थायां दृश्यते सः सुषुप्तौ नास्ति इति अनात्मनां व्यावृत्तिर्भवति। अनुवृत्ते व्यावृत्तस्य अन्वयेन व्यतिरेकः इत्यर्थः। तर्कश्च अनुवृत्ततादात्म्येन प्रतीयमानं जडम् अनुवृत्ततादात्म्येन अनुवृत्तस्य आत्मनः तादात्म्येन प्रतीयमानं जडं यदि सत्यं स्यात्, यदि तादृशं जडं सत्यं स्यात् तदा मिथो व्यावृत्तं न स्यात्, तदा अनात्मा जडं मिथः व्यावृत्तं न स्यात्, परस्परं व्यावृत्तं न स्यात्। इत्युक्ते एकस्मिन् अनात्मनि सति अन्यः अनात्मा नास्ति, अन्यस्मिन् अनात्मनि सति अयम् अनात्मा नास्ति इति अनात्मना मिथो व्यावृत्तत्वम् अस्माभिरनुभूयते। तादृशः अनुभवः सत्यत्वे सति न स्यात् इति चतुर्थः अन्वयव्यतिरेकः। न चतुर्थः, पञ्चमः अन्वयव्यतिरेकः। एतत् सर्वम् अन्यत्र विस्तरेण प्रतिपादितं वर्तते, अत्र तु निर्देशमात्रः क्रियते। अन्येषु केषुचित् ग्रन्थेषु एतच्च सर्वेषां वेदान्तानुकूलतर्काणां चतुर्लक्षणी मीमांसा प्रतिपादितानाम् उपलक्षणम् इत्यभियुक्ताः। एतत् अन्वयव्यतिरेकरूपं सर्वं सर्वेषां वेदान्तानुकूलतर्काणां, वेदान्तानुकूलाः बहवस्तर्काः वर्तन्ते। ते सर्वेपि तर्काः चतुर्लक्षणी मीमांसा प्रतिपादिताः सन्ति। चतुर्लक्षणी मीमांसा इत्युक्ते ब्रह्मसूत्राणि। ब्रह्मसूत्राणि चतुर्षु अध्यायेषु विभक्तानि सन्ति। तस्मात् चतुर्लक्षणी इत्युच्यते। चतुर्लक्षणी मीमांसा तत्र प्रतिपादितानाम् उपलक्षणं, तत्र अनेके तर्काः तत्र प्रतिपादिताः सन्ति, तेषाम् एतत् उपलक्षणम्। इत्युक्ते एते पञ्च एव अन्वयव्यतिरेकाः इति न, एते उपलक्षणमात्राः भवन्ति। अन्येपि बहुधा तर्काः ब्रह्मसूत्रेषु प्रतिपादिताः सन्ति इत्यभिप्रायः। तत्सर्वं मिलित्वा श्रवणादिकं भवति। विस्तरस्तु वेदान्तकल्पलतिकायाम् अनुसन्धेयः अस्य विस्तरः एतेषाम् अन्वयव्यतिरेकाणां विस्तरेण प्रतिपादनम्, अन्येषामपि श्रवणादीनां विस्तरेण प्रतिपादनम् अस्मिन् ग्रन्थेन प्रदर्श्यते। तत् मधुसूदनसरस्वतीसूरिभिः कृते अन्यस्मिन् ग्रन्थे वेदान्तकल्पलतिकायां, वेदान्तकल्पलतिका इति अन्यः कश्चन ग्रन्थो वर्तते। एतैरेव आचार्यैः ग्रन्थकृद्भिः कृतो ग्रन्थः, तत्र अनुसन्धेयः, तत्र अस्य विस्तरः द्रष्टव्यः।
अत्र एतावन्मात्रं प्रतिपादितुमिष्टं यत् श्रवणादीनामपि तर्करूपत्वम् अस्माभिरभ्युपगम्यते। तस्मात् श्रवणादीनि इच्छाधीनानि मानसव्यापाराणि भवन्ति, मानसव्यापाररूपाणि भवन्ति इति कृत्वा श्रवणादिषु विधिरुपपद्यते इति। यदि श्रवणादीनां ज्ञानरूपत्वं स्वीक्रियते तर्हि तेषु विधिः उपपादयितुं न शक्यते। किन्तु यदि श्रवणादीनां तर्करूपत्वं स्वीक्रियते तर्हि तत्र विध्युपगमे कोऽपि दोषः नास्ति इत्येतावन्मात्रमत्र विवक्षितम्। अस्य विस्तारः अन्यत्र क्वचिदस्ति। इदानीं प्रकृतमनुसरामः। तदेवं सुषुप्त्यवस्थायाम् अस्ति आनन्दभोगः तद्भोक्ता च सुषुप्त्यभिमानी प्राज्ञ इत्युच्यते। इदानीं प्रकृतं किम् इत्युक्ते अवस्थात्रयं, तत्रापि सुषुप्त्यवस्था प्रकृता वर्तते। प्रसंगेन किञ्चिदन्यद् प्रतिपादितम्। वस्तुतः सुषुप्त्यवस्था विचार्यमाणा वर्तते। तदेवं सुषुप्त्यवस्थायाम् अस्य आनन्दभोगः, सुषुप्त्यवस्थायाम् अस्य आनन्दभोगः अस्ति, आनन्दस्य भोगः अस्ति। तद्भोक्ता च सुषुप्त्यभिमानी, सुषुप्त्यभिमानी आनन्दस्य भोक्ता भवति, सः प्राज्ञः इत्युच्यते। एतत् सर्वं प्रतिपादितं पूर्वम्। तस्य प्राज्ञत्वं कथं, कुतः प्राज्ञ इत्युच्यते इति चेत् प्रकर्षेण अज्ञत्वात् तदानीं विशेषावच्छेदाभावेन प्रकृष्टज्ञानत्वाद्वा। कथं सः प्राज्ञः इत्युच्यते इत्यत्र पक्षद्वयम् उपस्थाप्यते। एकः पक्षः प्रकर्षेण अज्ञत्वात् प्राज्ञः, अयं प्रकर्षेण अज्ञो भवति, पूर्णरूपेण अज्ञो भवति। कुतः? तत्र विशेषज्ञानं किमपि नास्ति, किमपि ज्ञानं नास्ति, वृत्त्यात्मकं ज्ञानं किमपि नास्ति तस्याम् अवस्थायां। तस्मात् प्रकर्षेण अज्ञः भवति, अज्ञानमात्रं तत्र तिष्ठति इति कृत्वा प्रकर्षेण अज्ञः इति एकः पक्षः। प्रकर्षेण अज्ञः प्राज्ञः इति। अपरः पक्षः तदानीं विशेषावच्छेदाभावेन, तदानीं सुषुप्त्यवस्थायां विशेषावच्छेदः नास्ति। तत्र विषयाकारः नास्ति। यद्यपि चैतन्यं वर्तते तथापि तच्चैतन्यं विषयाकारेण न स्फुरति इति विशेषावच्छेदाभावेन चैतन्यस्य विशेषावच्छेदः नास्ति। नामरूपाकारेण चैतन्यस्य स्फुरणं न भवति। तस्मात् प्रकृष्टज्ञत्वाद्वा, प्रकृष्टज्ञः, ज्ञः इत्युक्ते जानाति इति ज्ञः, अयं प्रकृष्टज्ञः उत्कृष्टः ज्ञः भवति। तस्य प्रकृष्टत्वं कथम् इति चेत्
व्याख्याता वदति विषयविशेषविषयकत्वस्य दुःखप्रयोजकत्वेन यदि तस्य ज्ञानं द्रष्टुः ज्ञानं विषयविशेषविषयकं भवति, कञ्चित् विषयविशेषं विषयीकरोति चेत् तदा किं भवति, तत्र दुःखं भवति। किन्तु यदा विषयविशेषः नास्ति, केवलं चैतन्यमेव तिष्ठति, तदा दुःखं नास्ति। दुःखाभावत्वात् अस्य ज्ञस्य प्रकृष्टत्वमुच्यते इति कृत्वा सः प्राज्ञो भवति। प्रकर्षेण जानाति इति प्राज्ञः। प्रकृष्टज्ञत्वात् इत्युक्ते प्रकर्षेण जानाति इति प्राज्ञः। यथा जाग्रदादिषु अवस्थासु जाग्रदवस्थायामपि ज्ञत्वं वर्तते, आत्मा जानाति, किन्तु किं जानाति, विषयं जानाति, तदा दुःखम् अनुभूयते। किन्तु सुषुप्त्यवस्थायाम् आत्मा वर्तते, किन्तु विषयज्ञानं नास्ति इति कृत्वा प्रकृष्टज्ञत्वम् उच्यते। प्रकृष्टं भवति, तस्य ज्ञत्वं प्रकर्षं प्राप्नोति। तदा अंतःकरणस्य लयेपि इदानीं काचित् शंका परिह्रियते। सुषुप्त्यवस्थायाम् अंतःकरणं लीनं तिष्ठति इत्यस्माकम् अनुभवः। सुषुप्त्यवस्थायाम् अंतःकरणं नास्ति, अंतःकरणं लीनं तिष्ठति, कारणे लीनं सत्तिष्ठति। इदानीं जीवः इत्युक्ते कः, जीवः वा प्रमाता वा इत्युक्ते कः इति चेत् अंतःकरणोपहितं चैतन्यं जीवः इति पूर्वमस्माभिर्दृष्टम्। अंतःकरणोपहितं चैतन्यं जीवः इति। किन्तु सुषुप्तौ अंतःकरणं नास्ति इत्युक्ते अंतःकरणरूपः उपाधिः नास्ति। जीवस्य उपाधिः सुषुप्तौ नास्ति। एवं सति तत्र जीवः अपि नास्ति इत्यायाति। यदि उपाधिः नास्ति तर्हि जीवोऽपि नास्ति। यावत्पर्यन्तं तस्य उपहितत्वमस्ति तावत्पर्यन्तमेव तस्य जीवत्वम्। अंतःकरणे उपाधौ लीने सति जीवत्वम् अपि अपगच्छति इति कश्चन ब्रूयात्। तस्मात् तत्र जीवः नास्ति इति। तस्य समाधानमिदमुच्यते। यद्यपि सुषुप्तौ अंतःकरणं लीनं तिष्ठति, तथापि तस्य संस्कारः सुषुप्तौ अस्ति। अंतःकरण संस्कारः सुषुप्तौ अप्यस्ति। तस्मात् अंतःकरण संस्कारेण उपहितं यच्चैतन्यं वर्तते तत् जीवचैतन्यं, तत्तु सुषुप्तौ अप्यस्ति इति कृत्वा सुषुप्तौ जीवाभावप्रसंगः निवार्यते। तदा च अंतःकरणस्य लये अपि सुषुप्तौ, तदा इत्युक्ते सुषुप्तौ
अंतःकरणस्य लये अपि अंतःकरणस्य लयो भवति, तथापि तत्संस्कारेण अवच्छेदात्। अंतःकरण संस्कारेण चैतन्यम् अवच्छिन्नं तिष्ठति। तस्मात् न जीवाभाव प्रसंगः। अंतःकरण संस्कारावच्छिन्नं चैतन्यं तदा वर्तते इति तत्र जीवाभाव प्रसंगः नास्ति। न वा सार्वज्ञापत्तिः अपि च तत्र सार्वज्ञापत्तिरपि नास्ति। यदि सुषुप्तौ जीवचैतन्यम् ईश्वरेण सह एकीभूतं भवति तर्हि जीवस्य सार्वज्ञं स्यात्। ईश्वरः सर्वज्ञः इत्यभ्युपगम्यते। सुषुप्तौ जीवचैतन्यम् ईश्वरेण एकीभूतं सत्तिष्ठति इति कृत्वा जीवस्य सुषुप्तौ सार्वज्ञापत्तिः आशङ्क्येत। तस्य समाधानमिदं, यद्यपि सुषुप्तौ अंतःकरणं नास्ति, किन्तु तथापि तत्संस्कारेण अंतःकरण संस्कारेण परिच्छिन्नमेव जीवचैतन्यं भवति। अंतःकरण संस्कारेण अवच्छिन्नमेव जीवचैतन्यं तिष्ठति इत्यतः ईश्वरेण सह सुषुप्तौ जीवस्य अत्यन्तम् एकीभावः नास्ति। सुषुप्तौ अपि जीवस्य ईश्वरेण भेदः वर्तते। कुतः? संस्कारावच्छेदात्। तस्मात् ईश्वरेण सह अत्यन्तम् अभेदः सुषुप्तौ जीवस्य नास्ति। तस्मात् तस्य सार्वज्ञापत्तिपरिहारः उपपद्यते। यदि जीवचैतन्यम् ईश्वरेण अत्यन्तम् अभिन्नं भवति तर्हि सार्वज्ञापत्तिः स्यात्, किन्तु तथा न भवति इत्यभिप्रायः। ईशाभेदप्रतिपादनं च शरीरेन्द्रियाद्यभिमानरहितत्वेन उपचारात्। यदि जीवः सुषुप्तौ ईश्वरेण अभेदं न प्राप्नोति तर्हि शास्त्रेषु जीवस्य ईश्वरेण अभेदापत्तिः श्रूयमाणा वर्तते। तस्याः का गतिः इति प्रश्नः आयाति। तस्य परिहारः अयम्: ईश्वराभेदप्रतिपादनं च सुषुप्तौ जीवस्य ईश्वराभेदप्रतिपादनं यत् शास्त्रेषु क्वचित् दृश्यते तत् उपचारेण उच्यते। न तु वास्तवम् ऐक्यं, किन्तु उपचारेण ऐक्यं भवति इति। कुतः उपचारः? शरीरेन्द्रियादि अभिमानरहितत्वेन। तस्यामवस्थायां जीवस्य शरीरेन्द्रियाद्यभिमानः नास्ति। अभिमानराहित्यात् उपचारेण ईश्वरेण ऐक्यं भवति इत्युच्यते। इदानीं स्थापयामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ ॐ ॐ ॐ ॐ।